त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यमास्त्वं ब्रह्मपूर्वस्वरो घनाधिपूर्वमुच्चार्य वर्णदीं तदनन्तरमनुस्वारपरतरः अर्धे तुलसितं तारेण रुद्धं एतत्तो मनुस्वरूपं गकारो पूर्वरूपम् आकारो मध्यमरूपम् अनुस्वराश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सगुंहितसन्धिः सैषा गणेश विद्या गणकऋषीणिचुत् गायत्रीश्छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं भाषमङ्कुशधारिणं रथं च वरदं हस्तैर्विप्राणमूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आदिभूतान्तसृष्ट्यादौ प्रकृते पुरुषत्परम् एवं ध्यायति यो नित्यं स योगी योगिनावरः नमो व्रातपतये नमो गणपतये नमो नमो व्रातपतये नमो नमो गणपतये नमो प्रमदपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय శ్రీవరదమూర్తయే నమః. ఇప్పుడు నమస్కరించుకొని స్వామివారి పాదాల దగ్గర పుష్పాలను వేయండి. అనండి విఘ్నేశ్వర భగవానికి, విఘ్నేశ్వర భగవానికి.